नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः हिरण्याय नमः हिरण्यलिङ्गाय नमः सुवर्णाय नमः सुवर्णलिङ्गाय नमः शिवाय नमः शिवलिङ्गाय नमः गणाय नमः गणलिङ्गाय नमः आत्मायै नमो नमः भवे भवेनाधि भवे तन्नो रुद्र प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो नमो स्वरूपाय वै नमो नमः सर्वो वै रुद्रस्य भवाय च महेश्वराय च नमः शिवाय च शिवधराय च त्र्यम्बकं ददामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृतात्